नमामि श्री वेंकटेशं सर्वानिष्टनिवारकं सर्वाभीष्टप्रदं श्रीशं रामार्याभीष्टदैवतं यत्कृपा कारुण्यबलात् श्रीमध्वशास्त्रं भाति मया अस्तु एषा भक्तियुक्ता रामाचार्य गुरुपादयो सेवा। नमो भगवते तस्मै सर्वतः परमायते सर्वप्राणिहृदिस्थाय वामनाय नमो नमः। पूर्वतन उपन्यासे भगवत् अनुष्ठानस्य ध्यान साधन प्रकारं ज्ञातवन्तः स्म। भगवद् ध्यानं तारतम्यान्तर्गतत्वेन कार्यम् इति भावेन देवता तारतम्यं प्रतिपादयति वेदपुरुषः अग्रतनमन्त्रद्वयेन। अथ प्रथमाध्यायस्य द्वितीयावल्यां दशमः मन्त्रः। अयं मन्त्रः 32 अक्षराण्योपेत अनुष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति इन्द्रियेभ्यः परा ह्यर्थः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः। भाष्ये इन्द्रियेभ्य इति मन्त्रं जडानाम् एव तारतम्यम् उच्यत इति अन्यथा प्रतीतिनिरासाय स्मृति समाख्यानेन व्याख्याति श्रीमदाचार्यः। देवेभ्य इन्द्रियात्मभ्यो जायांसः अर्थाभिमानिनः सोमवित्तपसूर्याप्प अश्वग्नीन्द्रेन्द्रसूनवः यमो दक्षश्च इन्द्रियेशाः सुपर्णी वारुणी तथा उमेति च अर्थमानिन्यः तिस्रो द्वित्वेगदेवताः मनोभिमानिनो रुद्रवीन्द्रशेषास्त्रयोऽपि तु ते श्रेष्ठा अर्थमानिभ्यः तेभ्यो बुद्धिः सरस्वती तस्या ब्रह्मा महान् आत्मा। देवेभ्यः इन्द्रियात्मभ्यः इन्द्रियमानिभ्यः इत्यर्थः। अनेन श्रुतौ इन्द्रियार्थादि शब्दाः अभिमानि अधिकरण न्यायेन तत् अभिमानि देवता परा इत्युक्तं भवति। ते के इन्द्रियदेवाः इति जिज्ञासायां भाष्यस्मृतिमन्त्रः सोम इति प्रारभ्य दक्षश्च इत्यन्तेन इन्द्रिय ईशाः इति दर्शयति। तत्र श्रोत्रस्य सोमः त्वचो वित्तपः चक्षुषः सूर्या रसनस्य आपो वरुणो घ्राणस्य अश्विनौ वाचः अग्निः पाण्योः इन्द्रः पादयोः इन्द्रसूनुः जयन्तः पायोः यमः गुह्यस्य दक्षः इति विवेकः। श्रोत्रादि अभिमानिनो इन्द्रियेभ्यः बहवः इति अन्यत्र अन्यथा उक्तौ अपि अविरोधः इति। तथा च इन्द्रियेभ्यः परा ह्यर्थः इति श्रुतिवाक्यस्य व्याख्यानं देवेभ्य इन्द्रियात्मभ्यो जायांसः
अर्थाभिमानिनः इति भाष्यमन्त्रवाक्येन ज्ञायते। के ते अर्थाभिमानिनः येषाम् इन्द्रियदेवेभ्यः उत्तमत्वम् इत्यतः भाष्ये सुपर्णी वारुणी उमेति चार्थमानिन्यः तिस्रो द्विद्वेगदेवताः इत्यनेन दर्शयति। अत्र रूपादयः पञ्चार्थाः सौपर्ण्याद्यास्तु तिस्रः। अतः कथं तासाम् अर्थविभागः इत्यतः स्पष्टतः उक्तं द्विद्वेके देवताः इति। द्वौ च एकश्च द्विद्वेके तेषां देवताः द्विद्वेकदेवताः। सुपर्णी वारुण्योः प्राप्तनिजपदत्वात् द्वयोः देवतात्वम्। उमाया तु अप्राप्तनिजपदत्वात् एकदेवतात्वम् इति विवेकः। तत्र सुपर्णी शब्दस्पर्शयोः, वारुणी रूपरसयोः, उमा गन्धस्य इति विवेकः इति वेदेशीय विवरणानुसारेण। यद्वा तत्र रूपरसयोः सुपर्णी, गन्धस्पर्शयोः वारुणी, शब्दश्च उमा इति विवेकः वादिराजीय प्रकाशिकानुसारेण। अत्र कल्पान्तरानुसारेण व्याख्यातत्वात् न विरोधः इति ज्ञातव्यम्। अर्थेभ्यश्च परं मनः इति श्रुतिवाक्यं व्याख्यातुम् आह भाष्ये मनोभिमानिनो रुद्रवीन्द्रशेषास्त्रयोऽपि तु ते श्रेष्ठा अर्थमानिभ्यः इति। अर्थेभ्यः अर्थाभिमानिनीभ्यः तिसृभ्यः मनः मनोभिमानिनो रुद्रौ इन्द्रशेषाः पराः इति। मनसस्तु परा बुद्धिः इति श्रुतिवाक्यं व्याख्याते तेभ्यो बुद्धिसरस्वती इति। मनोभिमानिभ्यः श्रेष्ठः बुद्धि तत्वाभिमानी सरस्वती इति भावः। बुद्धेरात्मा महान् परः इति श्रुतिवाक्ये वैयधिकरण अप्रतीति निरासाय भाष्ये तद्व्याचष्टे तस्या ब्रह्मा महान् आत्मा इति। वायुः अपि ग्राह्य। महान् महत्तत्वाभिमानी आत्मा विरिञ्चः इति यावत्। अस्याः सरस्वत्याः महान् महत्तत्वाभिमानी आत्मा विरिञ्चः परः इति भावः। अतो श्रुतिमन्त्रस्य अयम् अर्थः स्यात् इन्द्रियेभ्यः श्रोत्रादि इन्द्रियादि अभिमानि देवेभ्यः इन्द्रादिभ्यः अर्थाः अर्थाभिमानि देवताः सौपर्णी वारुणी उमा च परा उत्तमाः। अर्थेभ्यश्च परं मनः मनोभिमानी देवता रुद्रादयः उत्तमाः। मनसस्तु परा बुद्धिः तत् अभिमानिनी सरस्वती। बुद्धेः महान् आत्मा महत्तत्वाभिमानी ब्रह्मा परः इति। इन्द्रियेभ्यः परा ह्यर्था अर्थेभ्यश्च परं मनः
मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः। अथ प्रथमाध्यायस्य तृतीयावल्याम् 11 मन्त्रः। अयं मन्त्रः 32 अक्षराण्योपेत अनुष्टुपछन्दोबद्धः। श्रुतिमन्त्रः अस्ति महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किंचित् सा काष्ठा सा परागतिः। अत्र भाष्ये पूर्वोक्त स्मृति समाख्यानस्य उर्वरितभागं शुचिमन्त्रस्य व्याख्यान्तर्गतं प्रदर्शयामः। ततो व्यक्ताभिधा रमा तस्यास्तु पुरुषो विष्णुः पूर्णत्वान्नैव तत्समः कश्चित् कुतश्चित् श्रेष्ठस्तु नास्ति इति किमु सा कथा। महतः परमव्यक्तम् इत्येतत् व्याख्यानं ततः अव्यक्त्याभिधा रमा इति। महतः चतुर्मुखात् अव्यक्तं प्रकृति अभिमानिनी श्रीः परा इति भावः। अव्यक्तात् पुरुषः परः इत्येतत् श्रुतिवाक्यस्य व्याख्यानं तस्यास्तु पुरुषो विष्णुः पूर्णत्वात् इति। अव्यक्तात् श्रीतत्वात् पुरुषः पूर्णत्वहेतुना पुरुषनामा विष्णुः परः इति भावः। पुरुषान्न परं किंचित् सा काष्ठा सा परागतिः इति श्रुतिवाक्यस्य व्याख्यानं कैमुत्यन्यायेन अनुसृत्य करोति। नैव तत्समः कश्चित् कुतश्चित् श्रेष्ठस्तु नास्ति इति किमु सा कथा इति। कुतश्चित् कुत्रापि देशकाले वा इत्यर्थः। सा पुरुषः काष्ठा अवधिः देवता तारतम्य विश्रांति भूमिः। स इति विधेयापेक्षया स्त्रीलिंगोक्तिः। परागतिः परम प्राप्तः इति। महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किंचित् सा काष्ठा सा परागतिः। इदानीम् अत्र एव विरमामि। उर्वरितविषयम् अग्रे अनुकरिष्यामः। श्रीकृष्णार्पणमस्तु।